नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः द्वाश्चत्वारिंशत् त्रयश्चत्वारिंशत् चतुश्चत्वारिंशत्तम श्लोकाः अहमत्र पठामि। यामिमां पुष्पिदां वाजं प्रवदन्त्यविपश्चिदः वेदवादरदा पार्थ नान्यदस्थीति वादिनः कामात्मानः स्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। अथ श्लोकस्य अस्य पदच्छेदः। याम् इमां पुष्पिदां वाजं प्रवदन्ति अविपश्चितः वेदवादरताः पार्थ न अन्यद् अस्ति इति वादिनः कामात्ममानः स्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया अपहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। अनन्तरं श्लोकस्य अन्वयः। हे पार्थ, वेदवादरताः अन्यद् न अस्ति इति वादिनः कामात्मनः स्वर्गपराः अविपश्चितः भोग ऐश्वर्यगतिं प्रति जन्मकर्मफलप्रदां क्रियाविशेषबहुलां याम् इमां पुष्पिदां वाजं प्रवदन्ति भोगैश्वर्यप्रसक्तानां समाधौ व्यवसायात्मिका बुद्धिः न विधीयते। अथ श्लोकस्य सारांशः। भो अर्जुन, वेदानाम् अर्थवादेषु तत्पराः अस्मात् परं नास्तीति वादयन्तः कामिनः स्वर्गप्राप्तिरेव परमलक्ष्यमिति मन्वानः मूढमदयः च भोग ऐश्वर्यप्राप्त्यर्थं पुनर्जन्म इति कर्मफलं दातव्यं बहुक्रियाविशेषान् अधिकृत्य अबलाः वाजः वदन्ति। भोग ऐश्वर्येषु अमितासक्तानां तेषाम् एकाग्रतायां निश्चितस्वरूपा विवेकबुद्धिः न भविता। धन्यवादः।